कालभैरवकवच सहस्रारे महाचक्रे कर्पूरधौले गुरुः पातु मां वटुको देवो भैरवाः सर्वकर्मसुः पूर्वश्यामसिताङ्गो माम् दिशि रक्षतु सर्वदा च रुरुः पातु दक्षिणे चण्डभैरवाः नैऋत्यां क्रोधनाः पातु उन्मत्ता पातु पश्चिमेः वायव्याम् मां कपाली च नित्यम् पायात् सुरेश्वराः भीषणो भैरवा पातु उत्तरास्याम् तु सर्वदाः संहारभैरवा पायाः ईशान्या च महेश्वराः उद्धर्व पातु विधाता च आकाले नन्दको विभुः सद्यो जातस्तुमापाया सर्वतो देवसेविताः रामदेवो वनान्ते च वने घोरस्थावतु जले तत्पुरुषा पातु सले ईशान्येव च काकिनीपुत्रकाः पातु पुत्रा न मे सर्वता प्रभुः काकिनीपुत्रका पातु दारास्तु दाकिनीसुताः पातु साकिनिका पुत्राः सैन्यं वय कालभैरवाः मालिनीपुत्रका पातु पशूनस्वानगञ्जास्तथाः महाकालोऽवतु क्षेत्रम् श्रियं मे शवतो गिराः वाद्यं वाद्यप्रियाः पातु भैरवो नित्यसम्पदाः इति भैरव कवच आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल आयकॉन प्रेस करा धन्यवाद